श्री परमात्मने नमः। ओम श्री परमात्मने नमः। आज हामी गीताको दोस्रो अध्यायको 31 नम्बरको श्लोकदेखि 40 नम्बरको श्लोकसम्म जानेछौँ, अभ्यास गर्नेछौँ है। स्वधर्ममपि चावेक्ष्य स्वधर्ममपि चावेक्ष्य स्वधर्ममपि चावेक्ष्य स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि न विकम्पितुमर्हसि न विकम्पितुमर्हसि न विकम्पितुमर्हसि स्वधर्ममपि चावेक्ष्य स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि न विकम्पितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्म्याधियुद्धात् श्रेयोऽन्यत् धर्म्याधियुद्धात् श्रेयोऽन्यत् न्यत् है। धर्म्याधियुद्धात् श्रेयोऽन्यत् क्षत्रियस्य न विद्यते क्षत्रियस्य न विद्यते क्षत्रियस्य न विद्यते स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्म्याधियुद्धात् श्रेयोऽन्यत् क्षत्रियस्य न विद्यते सुंदर। धर्म्याधियुद्धात् श्रेयोऽन्यत् क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नम् यदृच्छया चोपपन्नम् यदृच्छया चोपपन्नम् स्वर्गद्वारमपावृतम् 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 यदृच्छया चोपपन्नम् स्वर्गद्वारमपावृतम् यदृच्छया चोपपन्नम् स्वर्गद्वारमपावृतम् सुखिनः क्षत्रियाः पार्थ सुखिनः क्षत्रियः पार्थ सुखिनः क्षत्रियाः पार्थ सुखिनः क्षत्रियः पार्थ सुखिनः क्षत्रियाः पार्थ सुखिनः क्षत्रियः पार्थ लभन्ते युद्धमीदृशम् लभन्ते युद्धमीदृशम् लभन्ते युद्धमीदृशम् लभन्ते युद्धमीदृशम् लभन्ते युद्धमीदृशम् लभन्ते युद्धमीदृशम् सुखिनः क्षत्रियाः पार्थ सुखिनः क्षत्रियः पार्थ लभन्ते युद्धमीदृशम्
लभन्ते युद्धमीदृशम् सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम् सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम् यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतम् यदृच्छया च प्रपन्नं स्वर्गद्वारमपावृतम् सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम् सुखिनः क्षत्रियः पार्थ लभन्ते युद्धमीदृशम् अथ चेत्त्वमिमं धर्म्यम् अथ चेत्त्वमिमं धर्म्यम् अथ चेत्त्वमिमं धर्म्यम् अथ चेत्त्वमिमं धर्म्यम् चेत्त्वमिमं चेत्त्वमिमम् अथ चेत्त्वमिमं धर्म्यम् अथ चेत्त्वमिमं धर्म्यम् सङ्ग्रामं न करिष्यसि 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 अथ चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि अथ चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च तथा स्वधर्मं कीर्तिं च ततः स्वधर्मं कीर्तिं च ततः स्वधर्मं कीर्तिं च ततः स्वधर्मं कीर्तिं च ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि हित्वा पापमवाप्स्यसि हित्वा पापमवाप्स्यसि यहाँ चाहिँ गुरुदेव यो स्वर्गमा अनुसार छ माथि यसमा त छैन त स्वधर्मं कीर्तिं च अनुस्वार छ यहाँ छैन ततः स्वधर्मं कीर्तिं च छ हजुर हित्वा पापमवाप्स्यसि हित्वा पापमवाप्स्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि तथा स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अथ चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि अथ चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि अथ चेत्त्वमिमं चेत्त्वमिमं धर्म्यं अथ चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि ठीक छ ततः भन्नुहोस् त अथ चेत्त्वमिमं धर्म्यं त्वम भएन त्यहाँ मिल्दैन होइन त्यहाँ मिल्दैन बिचमा हो के थियो अथ चेत्त्वमिमं अथ चेत्त्वमिमं चेत्त्वमिमं अथ चेत्त्वमिमं चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि ठीक छ अभ्यास गर्नु होला ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि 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 कथयिष्यन्ति ते व्ययाम् कथयिष्यन्ति ते व्ययाम् कथयिष्यन्ति ते व्ययाम् कथयिष्यन्ति ते व्ययाम् कथयिष्यन्ति ते व्ययाम्
व्ययाम कथयिष्यन्ति ते व्ययाम् व्ययाम है अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम् व्ययाम व्ययाम है ते व्ययाम् संभावितस्य चाकीर्तिर् सम्भावितस्य चाकीर्तिर् संभावितस्य चाकीर्तिर् सम्भावितस्य चाकीर्तिर् संभावितस्य चाकीर्तिर् सम्भावितस्य चाकीर्तिर् मरणादतिरिच्यते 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 संभावितस्य चाकीर्तिर्मरणादतिरिच्यते सम्भावितस्य चाकीर्तिर्मरणादतिरिच्यते यसमा चाहिँ के छ मरणादतिरिच्यते छ। दतिरिच्यते हो मरणात् अतिरिच्यते शब्द हो मृत्युभन्दा पनि धेरै कष्ट हुन्छ भनेर भनिएको छ त्यो अर्थ ठिक छ अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम् अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम् संभावितस्य चाकीर्तिर्मरणादतिरिच्यते सम्भावितस्य चाकीर्तिर्मरणादतिरिच्यते भयाद्रणादुपरतम् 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 मंस्यन्ते त्वां महारथाः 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 भयाद्रणादुपरतं मंस्यन्ते त्वां महारथाः भयाद्रणादुपरतं मंस्यन्ते त्वां महारथाः येषां च त्वं बहुमतो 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 भूत्वा यास्यसि लाघवम् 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 येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम् येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम् भयाद्रणादुपरतं मंस्यन्ते त्वां महारथाः भयाद्रणादुपरतं मंस्यन्ते त्वां महारथाः येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम् येषां च
अवाच्यवादांश्च बहून् अवाच्यवादांश्च बहून् अवाच्यवादांश्च बहून् अवाच्यवादांश्च बहून् अवाच्यवादांश्च बहून् अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः वदिष्यन्ति तवाहिताः वदिष्यन्ति तवाहिताः वदिष्यन्ति तवाहिताः वदिष्यन्ति तवाहिताः वदिष्यन्ति तवाहिताः हिताः है अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः सुंदर निन्दन्तस्तव सामर्थ्यं निन्दन्तस्तव सामर्थ्यं निन्दन्तस्तव सामर्थ्यं निन्दन्तस्तव सामर्थ्यं निन्दन्तस्तव सामर्थ्यं निन्दन्तस्तव सामर्थ्यं ततो दुःखतरन्नु किम् ततो दुःखतरं नु किम् ततो दुःखतरन्नु किम् ततो दुःखतरं नु किम् दुःखतरन् एक साथ ला दुःखतरन्नु किम् ततो दुःखतरन्नु किम् ततो दुःखतरं नु किम् सुंदर निन्दन्तस्तव सामर्थ्यं ततो दुःखतरन्नु किम् निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम् अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः अवाच्यवादांश्च बहून् वदिष्यन्ति वदिष्यन्ति तवाहिताः तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरन्नु किम् निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम् हतो वा प्राप्स्यसि स्वर्गम् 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 जित्वा वा भोक्ष्यसे महीम् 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 हतो वा प्राप्स्यसि स्वर्गम् जित्वा वा भोक्ष्यसे महीम् हत्वा वा हतो वा प्राप्स्यसि स्वर्गम् जित्वा वा भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय तस्मादुत्तिष्ठ कौन्तेय तस्मादुत्तिष्ठ कौन्तेय तस्मादुत्तिष्ठ कौन्तेय तस्मादुत्तिष्ठ कौन्तेय तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः युद्धाय कृतनिश्चयः युद्धाय कृतनिश्चयः युद्धाय कृतनिश्चयः युद्धाय कृतनिश्चयः युद्धाय
युद्धाय कृतनिश्चयः तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम् हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा सुखदुःखे समे कृत्वा सुखदुःखे समे कृत्वा दुःखे दुःखे सुखदुःखे समे कृत्वा सुखदुःखे समे कृत्वा सुखदुःखे समे कृत्वा सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ लाभालाभौ जयाजयौ लाभालाभौ जयाजयौ लाभालाभौ जयाजयौ लाभालाभौ जयाजयौ लाभालाभौ जयाजयौ सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व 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 नैवं पापमवाप्स्यसि नैवं पापमवाप्स्यसि नैवं पापमवाप्स्यसि नैवं पापमवाप्स्यसि नैवं पापमवाप्स्यसि नैवं पापमवाप्स्यसि ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि येषा ते विहिता साङ्ख्ये येषा ते विहिता साङ्ख्ये एषा ते भीता सङ्ख्ये एषा ते विहिता साङ्ख्ये एषा ते भीता सङ्ख्ये एषा ते विहिता साङ्ख्ये एषा ते भीता सङ्ख्ये बुद्धिर्योगे त्विमां शृणु बुद्धिर्योगे तिमां शृणु बुद्धिर्योगे त्विमां शृणु बुद्धिर्योगे तिमां शृणु बुद्धिर्योगे त्विमां शृणु बुद्धिर्योगे तिमां शृणु एषा ते विहिता साङ्ख्ये बुद्धिर्योगे त्विमां शृणु एषा ते भीता सङ्ख्ये बुद्धिर्योगे तिमां
बुद्ध्या युक्तो यया पार्थ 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 कर्मबन्धं प्रहास्यसि कर्मबन्धं प्रयास्यसि कर्मबन्धं प्रहास्यसि कर्मबन्धं प्रहास्यसि कर्मबन्धं प्रहास्यसि कर्मबन्धं प्रहास्यसि बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रयास्यसि प्रहास्यसि प्रहास्यसि बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रयास्यसि प्रहास्यसि प्रहास्यसि एषा ते विहिता साङ्ख्ये बुद्धिर्योगे त्विमां शृणु एषा ते भीता साङ्ख्ये बुद्धियोगे त्विमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि प्रहास्यसि ठीक छ नेहा प्रहास्यसि प्रहास्यसि ठीक छ नेहाभिक्रमनाशोऽस्ति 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 प्रत्यवायो न विद्यते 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 नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य स्वल्पमप्यस्य धर्मस्य स्वल्पमप्यस्य धर्मस्य स्वल्पमप्यस्य धर्मस्य स्वल्पमप्यस्य धर्मस्य स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् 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 स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात्
स्वल्पमप्यस्य धर्मस्य स्वल्पम अपि अस्य धर्मस्य अर्थ यसरी निक्लिन्छ थोरै पनि यदि धर्मको हामीले सङ्ग्रह गर्यौँ भनेदेखि जन्म मृत्यु रूपी संसार चक्रबाट हामी बाँच्न सक्छौँ भनेर बताइएको छ। स्वल्पम अपि अस्य धर्मस्य हो, स्वल्पम अपि अस्य धर्मस्य। त त्यसलाई एउटा व्याकरणको सूत्रको द्वारा त्यो अपिला अप्य भएको छ, इको याणची लागेर, अनि स्वल्पम अपि हो, स्वल्पमप्यस्य स्वल्पम अपि अस्य धर्मस्य है। मप्य धर्मस्य त्रायते महतो भयात् है। धर्मस्य मप्यस्य मपि अस्य मप्यस्य है। प्यस्य धर्मस्य त्रायते महतो भयात्। ओ